धरास्तोत्रम् वन्दे वन्दारु मन्दारमिदिरानन्दकन्दलम् अमन्दानन्दसन्दः बन्धुरं सिन्धुराननम् आगं हरे फूलकभूषणम् आश्रयति धूङ्गनेपमुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरम्पागलीला माङ्गल्यतास्तु मम मङ्गलदेवताः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्र प्रणिहितानि गतानि माला दृश्य मधुकरिव महत्वलेया सा मे श्रियं दिशतु सागरसम्भवयः आमिलिताख्यमधिगम्य मुदा मुकुन्दम् आनन्दकं दमनीमेषममङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ननेत्रं भृत्य भवेत्मनभुजं वशयं गणयः बाहुतरे मधुजितः श्रितकस्तुभया हरवळिव हरिनीलमयी विभाति कामप्रदा भवतपि कटाक्षमाला कल्याणमावहतु मे कमलालयः यः कालम्बुदनिरलितरस कैटभारेः धाराधारे स्फुरति तटितङ्गनेव मातुश्च मस्तजगतं महनीयमूर्तिः भद्राणि मे दिशतु भगवनन्दनया प्राप्तं पदं प्रथमतः खलु यप्रभावात् माङ्गल्यभाजी मधुमथिनी मन्मथेन मर्जापते तदिह मन्थरमीक्षणार्थ मण्डलासञ्च मकरालय कन्यकाः विश्वमरेन्द्रपदभिं ब्रह्मदानदाख्यम् आनन्दहेतुरधिकं मुरविदुष्यपि ईशनिषीदतु मयि क्षणमीक्षणार्थम् इन्दिवरदर सहदरमीदिरायाः इष्टाविशिष्टमतयपि यः दयाद्रः दृष्ट्या त्रिविष्टपम्पदं सुलभं लम्भते दृष्टिप्रहृष्टकमलदर दीप्तिरिष्टं पुष्टिकुशिष्ट मम पुष्करविष्टराः दयानुपवनं द्रविणं बुधारा मस्किनं किञ्चनं विहगिशस्य विषन्ने दुष्कर्म घर्ममन्य चिराय दूरं नारायण प्रणयिनी नयनं गुभाः गिरिदेवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताये तस्यै नमः श्रीभुवनैकगुरुस्तरुण्य श्रुत्य नमस्ते शुभकर्मफलप्रसृत्य प्रत्य नमस्ते रुमणीय गुणार्वाये सत्ये नमस्तु श्रुतपत्रनिकेतनाये पुष्टे नमस्ते पुरुषोत्तम वल्लभाये नमस्ते नालिकमी भाननाये नमस्तुते दुर्गोधिदजन्मभूमये नमस्तुते सोममृतसोदराये नमस्तुते नारायणं वल्लभाये
नमस्तुते हेमम्बुजपीठिकायै नमस्तुते भूमण्डलनायिकायै नमस्तुते देवविन्दयापरायै नमस्तुते सारगायुधवल्लभायै नमस्तुते देव्यो भृगनन्दनायै नमस्तुते विष्णुरुरसिस्थितायै नमस्तुतं लग्नकमललायै नमस्तुदामोदरवल्लभायै नमस्ते गात्यं कमलेक्षणायै नमस्ते भूत्य भुवनप्रसूत्य नमस्ते देवादिभिरचितायै नमस्ते नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियाणां दानानि साम्राज्यदानविभवानि शिरोरुहाक्षि त्वद्नन्दनानि दुरितदरण्यदनानि मामेव मातरनि संकल्यन्तु मान्ये यत्कटाक्षसमुपानसनाविधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनं गमनस्ये त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरजहस्ते धावलतमं सुखगं भ्रमाल्यशोभे भगवति हरिवल्लभे मनज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्धस्तिभिः कनकुम्भमुखावसृष्ट स्वगार्हिण विमलचारुजलं दागिं प्रातर्नमामि जगतं जननीमशेष लोकादिनाथ गृहिणीम् अमृताब्धिपुत्रीम् कमले कमलाख्य वल्लभे त्वं कर्णपूरतरङ्गितरपङ्गे अवलोकय मम किचननं प्रथमपात्रं कृत्रिमं दयाः स्तभूतिः स्ततिभिरनुभिरनहं त्रयीमयी त्रिभुवनं मातरं रमां गुणाधिका गुरुतर भाग्यभागिनी भवन्ति ते भुवि बुधभावितशयः सुवर्णधरस्तोत्रं यच्छं कराच्छयं निमित्तं त्रिसन्ध्ययः पठन्यत से कुबेरसमभवेत् इति श्रीमद्परमहंस परिव्राजकाचार्यस्य श्रीगोविन्द भगवपूज्यपादशिष्यस्य श्रीमञ्चः करभगवत कृत कनकधारस्वतं सम्पूर्णम् वन्दे वन्दारु मन्दारमिदिरनन्दकन्दलम् अमन्दानन्दसन्दः बन्धुरं सिन्धुराननम् अगंहरे फूलकभूषणमाश्रयति भृङ्गाङ्गनेपमुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरम्पागलिला माङ्गल्यतास्तु मम मङ्गलदेवताः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्र पाप्रणिहितानि गतानि माला दृश्यमधुकरिव महत्फलेया सा मे श्रियन्दिशतु सागरसम्भवयः आमिलिताख्यमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनीमेषममं गतन्त्रम् आकेकरस्थितकनीनिकपक्ननेत्रं धृत्य भवेन्मनभुजं वशयं गणयः बाहुतरे मधुजितः श्रितकस्तुभेया
हरबलिव हरिनीलमयी विभाति कामप्रदा भगवतपि कटाक्षमाला कल्याणमावहतु मे कमलालयः यः कालम्बुदनिललितरस कैटोभारेः धाराधारे स्फुरति तटितङ्गनेव मातुश्च मस्तजगतं महनीयमूर्तिः भद्राणि मे दिशतु भगवनन्दनया प्राप्तं पदं प्रथमतः खलु यप्रभावात् माङ्गल्यभाजी मधुमाथिनी मन्मथेन मर्जापते तदिह मन्थरमीक्षणार्थ मण्डलासञ्च मकरालय कन्यकाः विश्वमरेन्द्रपदवीं ब्रह्मदानदाख्यम् आनन्दहेतुरधिकं रविदुष्योऽपि ईशो निषीदतु मयि क्षणमीक्षणार्थम् इन्दिवरदर सहदरमीदिरायाः इष्टाविशिष्टमतयपि यः दयाद्रः दृष्ट्या त्रिविष्टपम्पदं सुलभं लम्भते दृष्टिप्रहृष्टकमलदर दीप्तिरिष्टं पुष्टिकुशिष्ट मम पुष्करविष्टरायः दयानुपवनं द्रविणं बुधारा मस्किनं किञ्चनं विहगिशस्य विषन्ने दुष्कर्म घर्ममवनीय चिराय दूरं नारायण प्रणयिनी नयनं बुभाः गिरिदेवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलय कैलिषु संस्थिताये तस्यै नमः श्रीभुवनैकगुरुस्तरुण्य श्रुत्य नमस्ते शुभकर्मफलप्रश्रुत्य प्रत्य नमस्ते रुमणीय गुणार्वाये सत्ये नमस्तु श्रुतपत्रनिकेतनाये पुष्टे नमस्ते पुरुषोत्तम वल्लभाये नमस्ते नालिकमीभाननाये नमस्तुते दुर्गोधितजन्मभूमये नमस्तुते सोममृतसोदराये नमस्तुते नारायणं वल्लभाये नमस्तुते हेमम्बुजपीठिकाये नमस्तुते भूमण्डलनायिकाये नमस्तुते देवविन्दया पराये नमस्तुते सारगायुधवल्लभाये नमस्तुते देव्य भृगनन्दनाये नमस्तुते विष्णुरुरसिस्थिताये नमस्तुतं लग्नकमलालये नमस्तुते दामोदरवल्लभाये नमस्ते गात्यं कमलेक्षणाये नमस्ते भृत्य भुवन प्रसूत्य नमस्ते देवादिभिरचताये नमस्ते नन्दात्मजवल्लभाये सम्पत्कराणि सकलेन्द्रियाणां दानानि साम्राज्यदानविभवानि शिरोरुहाक्षि त्वद्नन्दनानि दुरितदरण्यदनानि मामेव मातरनि संकलयन्तु मान्ये यत्कटाक्षसमुपानसनाविधि सेवकस्य सकलार्थसम्पदः
सन्तनोति वचनं गमनस्य त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरजहस्ते धवलतमं सुखगं धमाल्यशोभे भगवति हरिवल्लभे मनज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। दिग्धस्तिभिः करकुम्भमुखावसृष्ट स्वाभार्हिण विमलचारुजलं दागिं प्रातर्नमामि जगतं जननीमशेष लोकाधिनाथ गृहिणीम् अमृताब्धिपुत्रीम्। कमले कमलाख्य वल्लभे त्वं करुणापूरतरङ्गितरपङ्गे अवलोकय मम किञ्चनं प्रथमपात्रं कृत्रिमं दयाः। स्तभूतिः स्ततिभिरनुभिरनुहं त्रयीमयी त्रिभुवनं मातरं रमां गुणाधिका गुरुतर भाग्यभागिने भवन्ति ते भुवि बुधभावितशयः। सुवर्णधरस्तोत्रं यच्छं कराच्छयं निमित्तं त्रिसन्ध्ययः पठनत से कुबेरसमभवेत् इति श्रीमद्परमहंस परिव्राजकाचार्यस्य श्रीगोविन्द भगवत्पूज्यपादशिष्यस्य श्रीमञ्चः करभगवत् कृत कनकधारस्य तं सम्प